इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान। तीर्थ क्षेत्र वो है जो एक विश्व का बहुत बड़ा तीर्थ क्षेत्र बन रहा है। पहला तीर्थ क्षेत्र है जो बनने के पहले ही चालू है। हालांकि पूज्य गुरुदेव के द्वारा पहली बार आचार्य श्री ने कुंडलपुर के अंदर ये बात कही थी कि मैं तो नहीं पहुंच पा रहा हूं, लेकिन मुझे और पाटनी जी को बुला के कहा, मेरा आपको आदेश है ज्ञानोदय का पंथ कल्याणक आपको करना है। आचार्य श्री का आदेश रूप शब्द कहा था, मेरा आदेश है, मेरी आज्ञा है। अशोक पाटनी थे, मैं आहार करके आया था, उस समय कुंडलपुर की बात है। तो मैंने कहा जैसी आपकी आज्ञा हो, भावना तो सबकी है। तो उन्होंने कहा कि देखो मेरी हालत अभी ऐसी है कि मेरा पहुंचना संभव नहीं है। तो मैं उस तरफ आचार्य श्री ने बढ़ाया भी, लेकिन होनहार को कौन रोक सकता है। फिर जो घटित हुआ लौटना पड़ा। चिंता मत करो, आचार्य श्री की आज्ञा है, बहुत जल्दी जल्दी नंबर आने वाला है। हाँ, लाइन में है, लिस्ट में है, और फाइल भी नीचे नहीं है, फाइल भी ऊपर ही है। हाँ, तो बहुत जल्दी वो तो एक अलौकिक कार्यक्रम होगा, सारे विश्व का कार्यक्रम होगा, सारे भारतवर्ष का कार्यक्रम होगा। और जिसकी मुझे आचार्य श्री ने आज्ञा दी हो उसके कार्यक्रम की तो फिर कहना ही क्या, वो तो चार चांद तो लगना ही लगना है। ह्रीं श्रीं क्लीं ऐं अर्हं बं मम हं सं तं पं बं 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 मं हं हं सं सं तं तं पं पं झं झं झ्वीं झ्वीं छ्वीं छ्वीं द्रां द्रां द्रीं द्रीं द्राव द्राव नमवते भगवते श्रीमते पवित्र जन संते स्वाहा। ओम रम सुगंधित पप्पू विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। जैसे श्वेत रहित विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम मल मूत्र रहित विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम हित मित वचन सहित विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम अतुल बल विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम श्वेत रक्त विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम अष्टाधिक सहस्र लक्षण विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम अष्टाधिक सहस्र लक्षण विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम संक्षेत्र संस्थान विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम वज्र विसल नाहन सनम विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम सुभिक्षता विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम आकाश गमन विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम चतुर्मुख विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम दया दृष्टि विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम उपसर्ग रहित विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम कमलाहर रहित विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम संपूर्ण कला विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम नख केश वृद्धि रहित विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। अपलक दृष्टि विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम छाया रहित विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। सर्वभाषा विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम मैत्री भाव विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम दिशा निर्मलता विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम निर्मल आकाश विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम सर्व ऋतु फल विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम निर्मल भूमि विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम स्वर्ण कमल विशेषणयुक्त श्री मुनिसुब्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम सुगंधित पवन। आभन विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम जय धुनि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम गंधोदक वृष्टि विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम कंटक भूरहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम पंची आश्चर्य विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम धर्म चक्र विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम अष्ट मंगल विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम अशोक वृक्ष विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम सिंहासन विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम भामंडल विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम छत्रतत्व विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम चतुष्षष्टि चामर विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम पुष्प वृष्टि विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम द्वंद्वी विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम दिव्य धुनि विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम अनंत ज्ञान विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम अनंत दर्शन विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम अनंत सुख विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम अनंत बल विशेषण युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम अवधि ज्ञान बुद्धि युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम मन प्रज्ञान बुद्धि युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम केवल ज्ञान बुद्धि युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम बीज बुद्धि युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम पदानुसार बुद्धि युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम दुर्घणत बुद्धि युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। दूरदर्शित बुद्धि युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम दूरस्मृत बुद्धि युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम दस पूर्वित बुद्धि युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम चतुर्दश पूर्वित बुद्धि युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम महिमा विज्ञ युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम लघ्मा विज्ञ युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम पराक्रम विज्ञ युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम ईशित विज्ञ युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम वसित विज्ञ युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम प्रतिघात विज्ञ युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम अंतर्ध्यान विज्ञ युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। कामरूप विज्ञ युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम नमस्तल गामी चरण क्रिया युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम जल चरण क्रिया युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम जंघा चरण क्रिया युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम फल पुष्प चरण क्रिया युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम अग्निधूम चरण क्रिया युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम मेघधारा चरण क्रिया युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम तंतु चरण क्रिया युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम ज्योतिष चरण क्रिया युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम मरुचरण क्रिया युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम सर्वतप युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम उग्रतप युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम दीपतप युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम तप तप युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम महातप युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम घोर तप युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम घोर पराक्रम तप युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम अघोर ब्रह्मचर्य तप युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम त्रियोग बल युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम आमोस युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम छैलस युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम जल्लौस युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम मल्लौस युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम विप्रौस युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम सर्वौस युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम मुख निर्विस युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम दृष्टि निर्विस युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। आसी विस युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। दृष्टि विस युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। क्षीर स्राव युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम मधु स्राव युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम अमृत स्राव युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम सर्पि स्राव युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम रम अक्षिण महान युक्त श्री मुनिनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ओम यरम अक्षीण महालय युक्त श्री मुनिस्मृतनाथ जिनेन्द्राय नमः। जलस्म्यान्ति स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रव द्रव नमो हते भगवते श्रीमते। ॐ ह्रीं क्रों मं पपुं खण्डे खण्डे जय जय दय दय पच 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 पच। ॐ बं यः सा छां छीं छौ छे छौं छं छ छिवीं ह्रां ह्रीं ह्रौ ह्रा द्रां द्रीं द्राव द्राव नमोहते भगवते श्रीमते ठाठा। भारतवर्ष में जितने आचार मुनियर का छुल्लक छुल्लिका हो समस्त आरोग्यतम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थं सर्वविघ्नमार्थं सर्व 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 परिष्टि परम पवित्राय नमो नमः। अस्माकं समस्त शांति धारकर्ता श्री शांति भट्टारक पादपत्र सद सद्धर्म सबलविद्रस्तु सद्धर्म स्वर्ग स्वर्ग प्रसिदंतुना। ओम विश्वाद्य श्री वर्धमान पद चतुर्विंशति अरहंतु भगवंत सर्वज्ञ प्रमुल अस्माकं श्रावक श्रेष्ठ श्री अजित जी कल्पना जैन राजेश जैन सुषमा जैन आरोग्यतम रूपल जैन डायमंड जैन समस्त परिवार से रेमंड जी आरुजा जैन आरना जैन आर्निक जैन दर्श जैन दिव्यम जैन समस्त परिवार सुख शांति समृद्धि श्री मंगल भावना डायमंड कलेक्शन दमोह निवासी समस्त परिवार से समस्त तीर्थरक्षक समस्त गौरक्षक समस्त विधानकर्ता श्री जय कुमार जी निष्ठा जैन हंसा जैन रीति जैन बेंगलुरु निवासी समस्त परिवार से श्री राजन जी ममता जैन वैभव जैन नेहा जैन नोवित जैन निवि जैन अजित जैन कल्पना जैन समस्त परिवार से दमोह निवासी समस्त मंगल भावना जयेश जी नवल चंद जी भावना जैन किंजल जैन कुणाल जैन सालूनी जैन क्रियांश जैन ऋषिका जैन अहमदाबाद निवासी समस्त परिवार से विवेक जी रमेश चंद जी कार्य में सफलता हेतु सर्व विघ्न बाधा निर्माण हेतु अहमदाबाद निवासी समस्त परिवार से श्रावक सृष्टि श्रीमती कुसुमलता जी स्वर्गीय श्री मदनलाल जी मनोज जैन हिमानी जैन मनीष जैन ऋतु जैन अरुणिमा जैन माही जैन मुदित जैन मोक्षिता जैन दिल्ली निवासी समस्त परिवार से संभव जैन के जन्मदिवस की मंगल भावना जड़ाव बाई जी कृष्ण कुमार जी सुनीति प्रभा जैन हिमानी जैन दिल्ली निवासी समस्त परिवार से सुश्री रेणु जैन सुभाष चंद जी डॉक्टर सरोज जी डॉक्टर अंजलि जैन आरव जैन आदित्य जैन आरती जैन कमल सारवी जैन कुबम जैन सोनीपत हरियाणा निवासी समस्त परिवार से दिव्य जी के रविंद्र कुमार जैन अभिनंदन जी सुमिन जैन रवि जैन अंजलि जैन आराध्या जैन निखिल जैन कामणी डिंग समस्त परिवार से राजश्रेयांश जी जन्मदिवस की मंगलभावना लसगरी सुनीता जैन राजेश कुमार जैन रौनक जैन सिद्धार्थ जैन रुचि जैन दीपेश जैन दिवेश जैन जबलपुर निवासी समस्त परिवार से नीरज जी गदिया जन्मदिवस की मंगल भावना ब्यावर निवासी समस्त परिवार से मुस्कान जी जन्मदिवस की बगरोई निवासी समस्त परिवार से महेश जी पटेरा आरोग्यता नमन जी समस्त परिवार से समस्त शांति धारक करता यहमुत्तम च सिद्धं तन्वन्तु सद्धर्म कायसु यहमुत्तम च सिद्धं प्रक्षन्तना। ओम नमोते भगवते श्रीमते श्री पारिस्थितंक श्रीरत्न रूपाय दिव्य तेजमूर्ति प्रभा मंडल मंडिता द्वादश अनंत चतुष्टय सहिता समूषण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दोषताय षट चतुरुस्ताय परमेष्टिपत्राय सम्यक ज्ञानाय सम्यक सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमयताय अनंत संसार चक्रवर्धनाय अनंत ज्ञान दर्शन विरुद्ध सुखाय त्रिलोक वसंकराय सत्य ज्ञानाय सत्य ब्रह्म ऋषि आर्यक श्रावक श्रावका प्रमुख चतुर्संभुनाशनाय घाति कर्म शंकराय अजराय अवाय अष्टमाकम श्रावक श्रेष्ठ श्री अजित कुमार जी कल्पना जैन राजेश जैन सुषमा जैन आरोग्यतम समस्त परिवार सुख शांति समृद्धि मंगल रूपल जैन डायमंड जी रेमंड जी आरो जी आरना जैन आर्निक जैन दर्श जैन दिव्यम जैन समस्त परिवार से दमोह निवासी समस्त वर्ग मंगल भावना जय कुमार जी निष्ठा जैन हंसा जैन दिति जैन बेंगलुरु निवासी समस्त परिवार से श्री राजन जी ममता जैन वैभव जैन नेहा जैन नोवित जैन निवि जैन समस्त परिवार से दमोह निवासी समस्त गुरु मंगल भावना जयेश जी नमल चंद जी भावना जैन किंजल जैन कुणाल जैन सालोनी जैन क्रियांश जैन ऋषिका जैन अहमदाबाद निवासी समस्त परिवार से विवेक जी रमेश चंद जी कार्य में सफलता हेतु सर्व विघ्न बाधा निर्माण हेतु अहमदाबाद निवासी समस्त परिवार से समस्त तीर्थरक्षक समस्त गौरक्षक समस्त विधानकर्ता कुसुमलता जी मदनलाल जी मनोज जैन हिमानी जैन मनीष जैन ऋतु जैन अरुणिमा जैन माही जैन मुदिता जैन मोक्षिता जैन दिल्ली निवासी समस्त परिवार से संभव जी के जन्मदिवस के उपलक्ष्य में जड़ाबाई जी कृष्ण कुमार जी सुनीत कुमार जी प्रभा जैन हिमानी जैन दिल्ली निवासी समस्त परिवार से सुश्री रेणु जी सुभाष चंद जी डॉक्टर सरोज जी डॉक्टर अंजलि जैन आरव जैन आदित्य जैन आरती जैन कमल जैन सारवी जैन कुमम जैन सोनीपत हरियाणा निवासी समस्त परिवार से श्री अजित जी कल्पना जैन राजेश जैन सुषमा जैन आरोग्यतम डायमंड जी रूपल जी रेमंड जी आरुजा आरना आर्निक दर्श जैन दिव्यम जैन दमोह निवासी समस्त परिवार में सुख शांति समृद्धि श्री मंगल भावना भाती समस्त वर्ग में सुख शांति हो। नीरज जी गदिया जन्मदिवस की मंगल भावना ब्यावर निवासी मुस्कान जैन बगरोई जन्मदिवस की मंगल भावना महेश जी पटेरा जैन पटेरा परिवार समाज पर की मंगल भावना श्री राजा जी श्रेयांश जैन जन्मदिवस की मंगल भावना दसगरी जी सुनीता जैन राजीव जैन कुमार रौनक जैन सिद्धार्थ जैन रुचि जैन दीपेश जैन दिवेश जैन जबलपुर निवासी पनागर निवासी समस्त परिवार श्री दिव्य जी रविंद्र कुमार जैन अभिनंदन जी सुमन जैन रवि जैन अंजलि जैन आराध्य जैन निखिल जैन बड़जत्य परिवार कामम डिंग समस्त परिवार समस्त शांति धारकर्ता सकल दिगंबर जैन समाज भारतवर्षा व्याधिम गिनंतो व्याधिम गिनंतो व्याधिम गिनंतो। श्री जनाभिषेकम पूजन प्रसाद अस्माकं समस्त शांति धारकर्ता शिवकानम सर्वदोष रोग शोक भय पीड़ा विनाशनम भवतो। ओम नमते भगवते पिक्षीणा सेतुसना दिव्य तेजोमर्तनसी शांतिनाथाय शांति कराय सर्व विघ्नाशन सर्वनाशन सर्वनाशन सर्वारिष्ट शांति कराय। ओम ह्राम ह्रीम सियाओ सरमा मम सर्वज्ञ शांतिम कुरु कुरु मम सर्वतुष्टिम कुरु कुरु मम सर्वपुष्टिम कुरु कुरु स्वाहा। मम कामां हनति कामां बलि कामां कृतं पापं वरं च अग्निवायवयां सर्वशत्रुविघ्नां सर्वोपसर्गां सर्वग्नभयां सर्वराजभयां सर्वचौरदुष्टभयां सर्वसाधिसिंहादिभयां सर्वग्रहभयां सर्वदोषप्रदानं च सर्वपरमन्त्रां सर्व आत्मघातं परघातं च सर्वसुरोगं कुक्षिरोगं अक्षिरोगं सरोगं जयरोगं च सर्व नरमारे सर्वजस्कोस्मय सुमारे सर्व सस्यधान वृक्ष लता गुल पत्त पुष्प फल मारे सर्व राष्ट्र मारे सर्व कुल विद्या साकनी डाकनी बयाने सर्व वेदनिया सर्व मोहिनिया सर्व पशमारे अस्माकं समस्त शांतिधर कर्ता समस्त तीर्थ रक्षक समस्त गौरक्षक समस्त विधान कर्ता समस्त श्रावक श्रावका उपस्थित जनाना जो भी व्हाट्सएप टीवी के माध्यम से शांतिधर समस्त वर्ग मंगला जिनके परिवार में कोई भी किसी प्रकार से रोगी हो समस्त परिवार स्वस्थ रहे। जो जिनका जन्मदिन जिनकी शादी की सालगिरह उनके लिए भी मंगल भावना समस्त सकल दिगंबर जिन समाज भारतवर्षण अशुक निजन दुखाने अशुक निजन दुखाने अशुक निजन दुखाने दुष्ट जन कतान मंत्र तंत्र दृष्टि मिष्टि दोषान सर्व दुष्ट देव दानव वीर नर हंस कृतोषान सर्वाष्ट कुल नाग जनित विस्मयानि सर्वस्था जंग सर्वाधिक कृतोषान सर्वसंकाष्ट पदाधिक कृतोषान शत्रु कृत मित्र प्रदेशनम मोहन वसी कणादि कृतोषान ओम अस्मभ्यम चक्र विक्रम सत्य तेजो बल सौर भी शांति पूरे पूरे सर्व जीवानंदा सर्व जनंदा सर्व अभ्यनंदा सर्वकुलम च सर्वराजनंदनम सर्वग्राम नगर कीट करबट मतम संभानंदनम सर्वानंदनम कुरु कुरु स्वाहा। इस सुखम कुल सुव्याधि विसन भजितम अभ्यंशनोत स्वस्तिरस्तु विदिते श्री शांतिरस्तु शिवमस्तु जयस्तु वित्तमरुस्तु अस्माकं समस्त शांति धारकर्ता तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु वृद्धिरस्तु दीर्घरस्तु कुलगोत सदा संतो सद्धारिम शिवलविद्यरस्तु। ओम ह्रीं श्रीं क्लीं मनस्याओ सा अनाहत विद्याय रमोरिहंतन शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं स्याओ सा अनाहत विद्याय रमोरिहंतन ह्रम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं स्याओ सा अनाहत विद्याय रमोरिहंतन शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं स्याओ सा अनाहत विद्याय रमोरिहंतन शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं स्याओ सा अनाहत विद्याय रमोरिहंतन ह्रम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं स्याओ सा अनाहत विद्याय रमोरिहंतन शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं स्याओ सा अनाहत विद्याय रमोरिहंतन ह्रम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं स्याओ सा अनाहत विद्याय रमोरिहंतन ह्रम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं स्याओ सा अनाहत विद्याय रमोरिहंतन ह्रम सर्व शांतिम कुरु कुरु स्वाहा। आयुर्वल्लिविलासं सकल सुत्तनुत्त सनल्पं धीरं वीरं शरीरं तृप्तिं सिद्धिं वृद्धिं समृद्धिं प्रत्यय तणय स्पै तुच्चै प्रतापं कांतिं शांतिं समाधिं मित्र तो जगतमा मतमा शांति धारा संपूजिकानां विद्पालिकानां यतीन्द्र सामान्य तपोधनानां दिशाष्टिराष्ट्रस्य पुरशिरज्ञ करोतु शांतिं भगवान जिनेन्द्र करोतु शांतिं भगवान जिनेन्द्र करोतु शांतिं भगवान जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान।